ये सर्वमातरं देवीं स्वोपास्यां न भजन्ति न शिवोपासना नित्या न विष्णोपासना तथा नित्योपास्ति परा देव्या नित्या श्रुत्यैव चोदिता किं मया बहु वक्तव्यं स्थाने संशय वर्जिते सेवनीयं पदाम्भोजं भगवत्या निरन्तरं नातः परतरं किञ्चित् अधिकं जगतीतले सेवनीया परा देवी निर्गुणा सगुणाथवा श्रीनारायण उवाच इति तस्य वचः श्रुत्वा राजर्षेर्धार्मिकस्य च प्रसन्नहृदया सर्वे गता स्वस्वनिकेतनम् एवं प्रभावा सा देवी तत्पूजाया फलं कियत् अस्तीति केन प्रष्टव्यं वक्तव्यं वा न केनचित् येषां तु जन्मसाफल्यं तेषां श्रद्धा तु जायते येषां तु जन्मसाङ्कर्यं तेषां श्रद्धा न जायते इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायाम् एकादशस्कन्धे देवीमाहात्म्ये बृहद्रथकथानकं नामाष्टादशोऽध्यायः अथैकोनविंशोऽध्यायः श्रीनारायण उवाच अथाथ श्रूयतां ब्रह्मन् सन्ध्यां माध्यान्निकीं शुभां यदनुष्ठानतो पूर्वं जायतेत्युत्तमं फलं सावित्रीं युवतीं श्वेतवर्णां चैव त्रिलोचनां वरदां चक्षमालाढ्यां त्रिशूलाभय हस्तकां वृषारूढां यजुर्वेदसंहितां रुद्रदेवतां तमोगुणयुतां चैव भुवर्लोकव्यवस्थितां आदित्यमार्गसञ्चारकर्त्रीं नमाम्यहम् आदिदेवीमथ ध्यात्वा च मनादि च पूर्ववत् अथ चार्घ्यप्रकरणं पुष्पाणि चिनुयात्ततः तदलाभे बिल्वपत्रं तोयेन मिश्रयेत्ततः ऊर्ध्वं च सूर्याभिमुखं क्षिप्त्वार्घ्यं प्रतिपादयेत् प्रातःसन्ध्यादिवत् सर्वमुपसंहारपूर्वकं मध्याह्ने केचिदिच्छन्ति सावित्रीं तु तदेतृतं रुचम् असम्प्रदायं तत्कर्म कार्यहाणि तु जायते कारणं सन्ध्ययोश्चात्र मन्देहनामरक्षसाः भक्षितुं सूर्यमिच्छन्ति कारणं श्रुतिचोदितम् अतस्तु कारणाद्विप्रः सन्ध्यां कुर्यात् प्रयत्नतः सन्ध्ययोरुभयोर्नित्यं गायत्र्या प्रणवेन च अम्भस्तु प्रक्षिपेत्तेन नान्यता श्रुतिघातकः आकृष्णेनेति मन्त्रेण पुष्पैर्वां भुवि मिश्रितम्
अलाभे भिल्व दूर्वादी पत्रेणोक्तेन पूर्वकम् अर्घ्यं दद्यात् प्रयत्नेन सांगं संध्याफलं लभेत् अत्रैव तर्पणं वक्ष्ये शृणु देवर्षि सत्तम भुव पुनः पुरुषं तु तर्पयामि नमो नमः यजुर्वेदं तर्पयामि मंडलं तर्पयामि च हिरण्यगर्भं च ततान्तरात्मानं तथैव च सावित्रीं च ततो देव मातरं संकृतिं तथा संध्यां तथैव युवतीं रुद्राणीं निमृजां तथा सर्वार्थानां सिद्धिकरीं सर्वमन्त्रार्थसिद्धिदां भूर्भुवस्व पुरुषं तु इति मध्याह्नतर्पणम् उदुत्यमीति सूक्तेन सूर्योपस्थानमेव च चित्रं देवानामिति च सूर्योपस्थानमाचरेत् ततो जपं प्रकुर्वीत मन्त्रसाधनतत्परः जपस्यापि प्रकारं तु वक्ष्यामि शृणु नारद कृत्वोत्तानो करो प्रातः सायं चाधः करो तथा मध्याह्ने हृदयस्थौ तु कृत्वा जपमुदीरयेत् पर्वद्वयमनामिक्याः कनिष्ठादि क्रमेण तु तर्जनीमूलपर्यन्तं करमाला प्रकीर्तिता गोघ्न पितृघ्नो मातृघ्नो भ्रूणः गुरुतल्पगः ब्रह्मस्वक्षेत्रहारी च यश्च विप्रसुरां पिबेत्